नमः। ॐ ऐं ह्रीं श्रीं पञ्चतन्मात्रसायकायै नमः। ॐ ऐं ह्रीं श्रीं निजारुणप्रभापूरमज्जब्रह्माण्डमण्डलायै नमः। ॐ ऐं ह्रीं श्रीं चम्पकाशोकपुण्डाकसौगन्धिकलसत्कचायै नमः। ॐ ऐं ह्रीं श्रीं गुरुविन्दमणिश्रेणीकनत्कोटीरमण्डितायै नमः। ॐ ऐं ह्रीं श्रीं अष्टमे चन्द्रविभ्राजननिकस्तनशोभितायै नमः। ॐ ऐं ह्रीं श्रीं मुखचन्द्रकलङ्काभद्रनाभिविशेषकायै नमः। ॐ ऐं ह्रीं श्रीं मदनस्मरमाङ्गल्यगृहतोरणचिल्लिकायै नमः। ॐ ऐं ह्रीं श्रीं वक्रलक्ष्मीपरिवाहचलन्मीनाभलोचनायै नमः। ॐ ऐं ह्रीं श्रीं नवचम्पकपुष्पा